यासान् देवा दिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपः शग्नस्योना भवन्तु शिवे नमः चक्षुषा पश्यतापः शिवया तनुवोप पृषत त्वचं मे सर्वागुं अग्निगुं रप्सुषदः हुवेवो मयि वर्चो बलमोजो निधत्त द्रुपदादिव मुञ्चतु द्रुपदा दिवेन्मुमुचानः स्विन्नस्नात्वी मलादिव पूतं पवित्रेण इवाज्यं आपशुन्धन्तु मैनसः त्रिराचामेत् द्विः परिमृज्य सकृदुपस्पृश्य यत्सव्यं पाणिं पादौ प्रोक्षति शिरः चक्षुषी नासिके श्रोत्रे पूर्वोक्त एवं गुण विशेषण विशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं मुख्यकाल अतिक्रमण दोष निर्हरणार्थं प्रायश्चित्त अर्घ्यपूर्वक प्रातरर्घ्य प्रदानं करिष्ये ॐ भूः ॐ भुवः ओगुं सुवः ॐ महः ॐ जनः ॐ तपः ओगुं सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरो ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः
भूर्भुवस्सुवः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् हगुंसः हगुंसः सुजिषत् शुचिषत् वसुः वसुः अन्तरिक्षसत् अन्तरिक्षसत् होतावेदिषत् होतावेदिषत् अतिथिः अतिथिः दुरोणसत् दुरोणसत् मृषद्वरसत् वृषद्वरसत् अर्थसत् अर्थसत् व्योमसत् व्योमसत् अब्जागोजा अब्जागोजा अर्थजा अर्थजा अद्रिजा अद्रिजा अर्थं बृहत् अर्थं बृहत् उद्यन्तम् उद्यन्तम् अस्तन्यन्तम् अस्तयन्तम् आदित्यम् आदित्यम् अभिध्यायन् अभिध्यायन् कुर्वन् कुर्वन् ब्राह्मणो ब्राह्मणो विद्वान् विद्वान् सकलम् सकलम् भद्रमश्नुते भद्रमश्नुते असावादित्यो असावादित्यो ब्रह्मेति ब्रह्मेति ब्रह्मैव सन् ब्रह्मैव सन् ब्रह्माप्येति ब्रह्माप्येति य एवं वेद य एवं वेद असावादित्यो ब्रह्मा असावादित्यो ब्रह्मा सन्ध्यान्तर्पयामि सन्ध्यान्तर्पयामि गायत्रीन्तर्पयामि गायत्रीन्तर्पयामि ब्राह्मीन्तर्पयामि ब्राह्मीन्तर्पयामि निमृजीन्तर्पयामि निमृजीन्तर्पयामि सन्ध्यान्तर्पयामि सन्ध्यान्तर्पयामि सावित्रीन्तर्पयामि सावित्रीन्तर्पयामि रौद्रीन्तर्पयामि रौद्रीन्तर्पयामि निमृजीन्तर्पयामि निमृजीन्तर्पयामि सन्ध्यान्तर्पयामि सन्ध्यान्तर्पयामि सरस्वतीन्तर्पयामि सरस्वतीन्तर्पयामि वैष्णवीन्तर्पयामि वैष्णवीन्तर्पयामि निमृजीन्तर्पयामि निमृजीन्तर्पयामि त्रिराचामेत् त्रिराचामेत् द्विः परिमृज्य द्विः परिमृज्य सकृदुपस्पृश्य सकृदुपस्पृश्य यत्सव्यं पाणिम् यत्सव्यं पाणिम् पादौ पादौ प्रोक्षति शिरः प्रोक्षति शिरः चक्षुषि चक्षुषि नासिके नासिके श्रोत्रे श्रोत्रे ओमित्येकाक्षरं ब्रह्मा ओमित्येकाक्षरं ब्रह्म अग्निर्देवता अग्निर्देवता ब्रह्म इत्यारुषम् ब्रह्म इत्यारुषम् गायत्रम् गायत्रम् छन्दम् छन्दम् परमात्मम् परमात्मौ स्वरूपम् स्वरूपम् सायुज्यम् सायुज्यम् विनियोगम् विनियोगम् आयातु आयातु वरदा देवी वरदा देवी अक्षरम् अक्षरम् ब्रह्म संमितम् ब्रह्म संमितम्
गायत्रीं गायत्रीम् छन्दसां छन्दसाम् मातेदम् मातेदम् ब्रह्म जुषस्व मे ब्रह्म जुषस्व मे यदह्नात् यदह्नात् कुरुते पापम् कुरुते पापम् तदह्नात् तदह्नात् प्रतिमुच्यते प्रतिमुच्यते यद्रात्र्यात् यद्रात्र्यात् कुरुते पापम् कुरुते पापम् तद्रात्र्यात् तद्रात्र्यात् प्रतिमुच्यते प्रतिमुच्यते सर्ववर्णे सर्ववर्णे महादेवी महादेवी सन्ध्याविद्ये सन्ध्याविद्ये सरस्वती सरस्वती ओजोसि ओजोसि सहोसि सहोसि बलमसि बलमसि भ्राजोसि भ्राजोसि देवानां देवानाम् धामनामासि धामनामासि विश्वमसि विश्वमसि विश्वायुः विश्वायुः सर्वमसि सर्वमसि सर्वायुः सर्वायुः